विभक्तिप्रत्ययप्रयुक्तः विकारः यस्मिन् पदे न भवति तत्पदम् अव्ययम् इति कथ्यते। सदृशं त्रिषु लिङ्गेषु सर्वासु च विभक्तिषु वचनेषु च सर्वेषु यन्नव्येति तदव्ययम्। त्रिषु लिङ्गेषु सर्वासु विभक्तिषु त्रिषु वचनेषु च अव्ययं समानरूपं भवति। उदाहरणार्थं कानिचन अव्ययानि: अन्तः, बहिः, अपि, अत्र, पुनः, एकदा, सर्वदा, सदा, इदानीं, नक्तं, सायं, प्रातः, साकं, सह, सार्धं, सम्यक्, इव, तथा, सर्वथा, च, वा, इति, वृथा,